अथ 37 सर्गः। महामात्रवचः श्रुत्वा रामो दशरथम् तदा अभ्यभाषत वाक्यम् तु विनयज्ञो विनीतवत्। त्यक्तभोगस्य मे राजन् वने वन्येन जीवतः किम् कार्यमनुयात्रेण त्यक्तसङ्गस्य सर्वतः। यो हि दत्त्वा द्विपश्रेष्ठम् कक्ष्यायाम् कुरुते मनः रज्जुस्नेहेन किम् तस्य त्यजतः कुञ्जरोत्तमम्। तथा मम सताम् श्रेष्ठ किम् ध्वजिन्या जगत्पते सर्वाण्येवानुजानामि चीराण्येवानयन्तु मे खनित्रपिटके चोभे समानयत गच्छत 14 वनेवासम् वर्षाणि वसतो मम अथ चीराणि कैकेयी स्वयमाहृत्य राघवम् उवाच परिधत्स्वेति जनौघे निरपत्रपा सचीरे पुरुषव्याघ्रः कैकेय्याः प्रतिगृह्यते सूक्ष्मवस्त्रमवक्षिप्य मुनिवस्त्राण्यवस्तः लक्ष्मणश्चापि तत्रैव विहाय वसने शुभे तापसाच्छादने चैव जग्राह पितुरग्रतः अथात्मपरिधानार्थम् सीता कौशेयवासिनी सम्प्रेक्ष्य चीरम् सन्त्रस्ता पृषती वागुरामिव सा व्यपत्रपमाणेव प्रगृह्य च सुदुर्मणाः कैकेय्याः कुशचीरे ते जानकी शुभलक्षणा अश्रुसम्पूर्णनेत्रा च धर्मज्ञा धर्मदर्शिनी गन्धर्वराजप्रतिमम् भर्तारमिदमब्रवीत् कथम् नु चीरम् बध्नन्ति मुनयो वनवासिनः इति ह्यकुशला सीता सा मुमोहमुहुर्मुहुः कृत्वा कण्ठे स्म सा चीरमेकमादाय पाणिना तस्थौ ह्यकुशला तत्र व्रीडिता जनकात्मजा तस्यास्तत्क्षिप्रमागत्य रामो धर्मभृताम् वरः चीरम् बबन्ध सीतायाः कौशेयस्योपरि स्वयम् रामम् प्रेक्ष्य तु सीताया बध्नन्तम् चीरमुत्तमम् अन्तःपुरचराणार्यो मुमुचुर्वारिनेत्रजम् ऊचुश्च परमायत्ता रामम् ज्वलिततेजसम् मत्सनैवम् नियुक्तेयम् वनवासे मनस्विनी पितुर्वाक्यानुरोधेन गतस्य विजनम् वनम् तावद्दर्शनमस्यानः सफलम् भवतु प्रभो लक्ष्मणेन सहायेन वनम् गच्छस्व पुत्रका नेयमर्हति कल्याणि वस्तुम् तापसवद्वने कुरु नो याचनाम् पुत्रसीता तिष्ठतु भामिनी धर्मनित्यस्वयम् स्थातुम् न हीदानीम् त्वमिच्छसि तासामेवम् विधावाच शृण्वन् दशरथात्मजः बबन्धैव तथा चीरम् सीतया तुल्यशीलया चीरे गृहीते तुतया सबाष्पो नृपतेर्गुरुः निवार्य सीताम् कैकेयीम् वसिष्ठो वाक्यमब्रवीत् अतिप्रवृत्ते दुर्मेधे कैकेयकुलपांसनि वञ्चयित्वा तु राजानम् न प्रमाणेव तिष्ठसि न गन्तव्यम् वनम् देव्या सीतया शीलवर्जिते अनुष्ठास्यति रामस्य सीता प्रकृतमासनम् आत्मा हि दाराः सर्वेषाम् दारसङ्ग्रहवर्तिना आत्मेयमिति रामस्य पालयिष्यति मेदिनीम् अथ यास्यति वैदेही वनम् रामेण सङ्गता वयमत्रानुयास्यामः पुरम् चेदम् गमिष्यति अन्तपालाश्च यास्यन्ति सदारो यत्र राघवः सहोपजीव्यम् राष्ट्रम् च पुरम् च सपरिच्छदम् भरतश्च स शत्रुघ्नश्चीरवासा वनेचरः वने वसन्तम् काकुत्स्थमनुवत्स्यति पूर्वजम् ततः शून्याम् गतजनाम् वसुधाम् पादपैः सह त्वमेकाशाधिदुर्वृत्ता प्रजानामहिते स्थिता न हि तद्भविता राष्ट्रम् यत्र रामो न भूपतिः तद्वनम् भविता राष्ट्रम् यत्र रामो निवत्स्यति न ह्यदत्ताम् महीम् पित्रा भरतः शास्तुमिच्छति त्वयि वा पुत्रवद्वस्तुम् यदि जातो महीपतेः यद्यपि त्वम् क्षितितलाद्गगनम् चोत्पतिष्यसि पितृवंशचरित्रज्ञः सोऽन्यथा न करिष्यति
तत्त्वया पुत्रगर्धिन्या पुत्रस्य कृतमप्रियम् लोकेन हि स विद्येत यो न राममनुव्रतः द्रक्ष्यस्यद्यैव कैकेयी पशुव्यालमृगद्विजान् गच्छतः सह रामेण पादपांश्च तदुन्मुखान् अथोत्तमान्याभरणानि देवि देहि स्नुषायै व्यपनीय चीरम् न चीरमस्याः प्रविधीयते तिन्यवारयत्तद्वसनम् वसिष्ठः एकस्य रामस्य वने निवासस्त्वयावृतः केकय राजपुत्री विभूषितेयम् प्रतिकर्म नित्यावसत्वरण्ये सह राघवेण यानैश्च मुख्यैः परिचारकैश्च सुसंवृता गच्छतु राजपुत्री वस्त्रैश्च सर्वैः सहितैर्विधानैर्नेयम् वृता ते वरसम्प्रदाने तस्मिंस्तथा जल्पति विप्रमुख्ये गुरौ नृपस्या प्रतिमप्रभावे नैव स्म सीता विनिवृत्तभावा प्रियस्य भर्तः प्रतिकारकामा इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अयोध्याकाण्डे 37 सर्गः।